निद्रितः इति रूपमपि साधु इति अस्माभिः उक्तं। तत् कथमिति पश्यामः। तदस्य संजातं तारकादिभ्य इतच इति एकं सूत्रम् अस्ति। अनेन सूत्रेण तदस्य संजातम् इत्यर्थे तारकादिगणे विद्यमानेभ्यः शब्देभ्यः इतच् प्रत्ययः विधीयते। तस्मात् निद्रा अस्य संजाता इत्यर्थे निद्रितः इति रूपं सिद्ध्यति। तथैव अन्येपि शब्दाः पुष्पाणि अस्य संजातानि इति पुष्पितः वृक्षः, गर्वितः, दुःखितः, व्याधितः, प्रतिबिम्बितः, रोमाञ्चितः, हर्षितः इत्यादयः अपि शब्दाः सिद्धाः भवन्ति।